अथ श्री सूक्तम् हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावः ताम् मावः जातवेदो लक्ष्मीमनपदामिनीम् यस्याम् हिरण्यम् विन्दे गङ्गाश्वम् पुरुषामहम् अश्वपूर्वाम् प्रथमध्याम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवी दुषताम् पांसो स्मृताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवदृष्टाम् दाराम् ताम् पद्मिनीम् शरणमहम् प्रपद्ये लक्ष्मीर्मेणस्य ताम् त्वाम् हृदये आदित्यवर्णे तपसोऽभि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलामृतपसानुदन्तुमायान्तरायश्च बाह्या लक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे श्रुत्पिपासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान्निर्णत मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाङ्गीषिणीम् ईश्वरी गुम् सर्वभूतानाम् तामिहोपह्वये श्रियम् मनसः कामाकूतिम् वाचः सत्यमसीमहि पशूनागुम् रूपमन्नस्य मयि श्रीश्रेयताङ्गिषः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् वाचय मे कुले मातरम् पद्ममालिनीम् आपश्रयन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवीम् मातरम् श्रियम् वाचय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावः आर्द्राम् यः करिणीम् ज्येष्ठिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावः ताम् मावः जातवेदो लक्ष्मीमरपदामिनीम् यस्याम् हिरण्यम् प्रभूतङ्गावोदास्योऽश्वानु विन्देयम् पुरुषानहम् यशुचिः प्रयतो भूत्वा भूयाराज्यमन्वहम् श्रियः पञ्चदशर्चञ्च श्रीकामः सततम् जपेत् आनन्दः कर्तमश्चैव चिक्लीत इति विश्रुताः अर्षयस्तेऽत्रयः पुत्रा स्वयम् श्रीरेव देवता पद्मानने पद्म ऊरु पद्माक्षी पद्मसम्भवे त्वम् माम् भजस्व पद्माक्षी येन सौख्यम् लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनम् मे दुषताम् देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनम् धान्यम् हस्त्यश्वाजाविदोरथम् प्रजानाम् भवसि माता आयुष्मन्तम् करोतु माम् चन्द्राभाम् लक्ष्मीमीशानाम् सूर्याभाम् श्रियमीश्वरीम्
चंद्र सूर्याग्नि सर्वाभाम श्री महालक्ष्मी उपास्महे। धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेजसोमं पिबसोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो नाशुकामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्सदा वर्षं तु देवि भावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विजोजिः मम प्रिये पद्मिनि पद्महस्ते पद्मालये पद्मधराय राक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व व्यासापद्मासनस्था विपुलकटितटी पद्मपत्रा जटाक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैस्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववन्दां लोकैकदीपाङ्गुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा परान्तुशोपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थाम् बालार्कोटिप्रतिभां त्रिनेत्रां भुजेहमम्बां जगदीश्वरीन्दां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः।